रुचिरा तृतीयो भागः अष्टम वर्गाय संस्कृत पाठ्यपुस्तकम् प्रवाचकः पाठकोपनाम राजीव नयनः पञ्चमः पाठः कंटकेनैव कंटकम्। मध्य प्रदेश के डिंडोरी जिले में परधानों के बीच प्रचलित एक लोक कथा है। यह पंचतंत्र की शैली में रचित है। इस कथा में यह स्पष्ट किया गया है कि संकट में चतुराई एवं प्रत्युत्पन्न मतित्व से बाहर निकला जा सकता है। आसीत कश्चित चंचलो नाम व्याधः पक्षी मृगादीनाम ग्रहणेन सह स्वीयां जीविकां निर्वाहयति स्म। एकदा सह वने जालं विस्तीर्य गृहं आगतवान्। अन्यस्मिन् दिवसे प्रातः काले यदा चंचलः वनं गतवान् तदा सह दृष्टवान् यत् तेन विस्तारिते जाले दौर्भाग्यात् एकः व्याघ्रः बद्धः आसीत्। सोचिन्तयत् व्याघ्रः मां खादिष्यति अतेव पलायनं करणीयम्। व्याघ्रः न्यवेदयत् भो मानव कल्याणं भवतु ते, यदि त्वं मां मोचयिष्यसि तर्हि अहं त्वां न हनिष्यामि। तदा सः व्याधः व्याघ्रं जालात् बहिः निरसारयत्। व्याघ्रः क्लान्तः आसीत् सोऽवदत् भो मानव पिपासु अहं, नद्याः जलमानीय मम पिपासां शमय। व्याघ्रः जलं पीत्वा पुनः व्याधम् अवदत् शमय मे पिपासा, साम्प्रतं बुभुक्षितोऽस्मि, इदानीम् अहं त्वां खादिष्यामि। चञ्चलः उक्तवान् अहं त्वत्कृते धर्मम् आचरितवान्, त्वया मिथ्या भणितं, त्वं मां खादितुमिच्छसि। व्याघ्रः अवदत् अरे मूर्ख, क्षुधार्ताय किमपि अकार्यं न भवति, सर्वः स्वार्थं समीहते। चञ्चलः नदीजलम् अपृच्छत्। नदीजलम् अवदत् एवमेव भवति, जनाः मयि स्नानं कुर्वन्ति, वस्त्राणि प्रक्षालयन्ति तथा च मलमूत्रादिकं विसृज्य निवर्तन्ते, वस्तुतः सर्वः स्वार्थं समीहते। चञ्चलः वृक्षम् उपगम्य अपृच्छत्। वृक्षः अवदत् मानवाः अस्माकं छायायां विरमन्ति, अस्माकं फलानि खादन्ति, पुनः कुठारैः प्रहृत्य अस्मभ्यं सर्वदा कष्टं ददति, यत्र कुत्रापि छेदनं कुर्वन्ति, यत्र कुत्रापि छेदनं कुर्वन्ति, सर्वः स्वार्थं समीहते। समीपे एका लोमशिका बद्रीगुल्मानां पृष्ठे नीलिना एतां वार्तां शृणोति स्म। सा सहसा चञ्चलमुपसृत्य कथयति, का वार्ता, माम अपि विज्ञापय। सः अवदत् अहः मातृस्वसः, अवसरे त्वं समागतवती, मया अस्य व्याघ्रस्य प्राणाः रक्षिताः, परम् एषः मामेव खादितुमिच्छति। तदन्तरं सः लोमशिकायै निखिलां कथां न्यवेदयत्। लोमशिका चञ्चलम् अकथयत् बाढं त्वं जालं प्रसारय। पुनः सा व्याघ्रम् अवदत् केन प्रकारेण त्वं एतस्मिन् जाले बद्धः इति अहं प्रत्यक्षं द्रष्टुमिच्छामि। व्याघ्रः तद्वृत्तान्तं प्रदर्शयितुं तस्मिन् जाले प्राविशत्। लोमशिका पुनः अकथयत्
संप्रति पुनः पुनः कूर्दनं कृत्वा दर्शय। सः तथैव समाचरत्। अनारतं कूर्दनेन सः श्रान्तः अभवत्। जाले बद्धः सः व्याघ्रः क्लान्तः सन् निःसहायो भूत्वा तत्र अपतत्। प्राणभिक्षामिव च अयाचत। लोमशिका व्याघ्रम् अवदत्, सत्यं त्वया भणितं सर्वः स्वार्थं समीहते। शब्दार्थः: व्याधः शिकारी बहेलिया, स्वीयां स्वयं की, दौर्भाग्यात् दुर्भाग्य से, बद्धः बंधा हुआ, पलायनम् पलायन करना भाग जाना, न्यवेदयत् नी अवेदयत् निवेदन किया, मोचयिष्यसि मुक्त करोगे छुड़ाओगे, निरसारयत् निह असारयत् निकाला, क्लांतः थका हुआ, पिपासुः प्यासा, शमय शांत करो मिटाओ, बुभुक्षितः भूखा, भणितम कहा, प्रक्षालयन्ति धोते हैं, विसृज्य छोड़कर, निवर्तन्ते चले जाते हैं लौटते हैं, उपगम्य पास आकर, विरमन्ति विश्राम करते हैं, कुठारोई कुल्हाड़ियों से, प्रहृत्य प्रहार करके, छेदनम काटना, लोमशिका लोमड़ी, नीलिना छुपी हुई, उपसृत्य समीप जाकर, मातृस्वसह हे मौसी, समागतवती पधारी आई, निखिलाम संपूर्ण, बाढ़म ठीक है अच्छा, प्रत्यक्षम अपने सामने, वृत्तांतम पूरी कहानी, प्रदर्शयितुम प्रदर्शन करने के लिए, प्राविशत प्र अविशत प्रवेश किया, कूर्दनम उछल कूद, अनारतम लगातार, श्रांत थका हुआ, प्रत्यावर्तत प्रति आ अवर्तत लौट आया,